श्रीपाशुपतस्तोत्रम्। ॐ नमो भगवते महापाशुपताय तुलबलवीर्यपराक्रमाय श्रीपञ्चनयनाय नानारूपाय नानाप्रहारणोद्धताय सर्वाङ्गरक्ताय भिन्नाञ्जन चयप्रख्याय श्मशानवेतालप्रियाय सर्वविघ्ननिकृन्तन रताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने अशङ्ख्यवक्त्रभुजपादाय तस्मीनसिद्धाय वेतालवित्राशिने शाकिनी शोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्नित्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरोणपाशाय क्षुद्रशूलाय जलज्जेग्रहाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् ओङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदाय फट् कुबेराय फट् त्रिशूलाय फट् मुग्धराय फट् चक्राय फट् पद्माय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् काङ्कलास्त्राय फट् पिच्छिकास्त्राय फट् छुरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यास्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पिलिच्छास्त्राय फट् गन्धर्वास्त्राय पूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रास्त्राय फट् शाकिन्यास्त्राय फट् योगिन्यास्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नमोऽस्त्राय फट् शिवस्त्राय फट् ईशान्यास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् शो नरसिंहास्त्राय फट् त्वष्टास्त्राय फट् सर्वास्त्राय फट् नः फट् वः फट् पा फट् हा फट् मा फट् श्री फट् पे फट् भू फट् भुव फट् स्व फट् महा फट् जना फट् तपा फट् सत्य फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वाकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् गुं फट् स्त्रुं फट् स्वां फट् लां फट् वैराग्यास्फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् हुंकारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गों गां फट् स्त्रौं स्त्रां फट् हौं हौं फट् भ्रामय भ्रामय फट् संतापय संतापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् संजीवय संजीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट्। ॐ नमः शिवाय।